आचार्यमतपाथोधौ बालानपि निनेषतां भीमतां कोऽपि गोपालपोतः पोतैवास्तु नः। चक्षुर्नाम कनीनिकान्तरगतं तेजोऽथ जिह्वाग्रगस्तोयांशो रसनं क्षितेरवयवो घ्राणं च घोणोदरे सर्वाङ्गप्रसृताश्च मारुतलवास्त्वं नाम कर्णोदरव्योमैव श्रवणं मनस्तु विभु तद्देहे च कार्यावहम् इत्यनेन श्लोकेन इन्द्रियाणि निर्दिष्टानि। इतः परं यत् तत्र निर्दिष्टं तद्विषये किञ्चित् निरूपणं क्रियते। प्रथमतः इन्द्रियाणां सिद्धिः कथम् इति निरूप्य अनन्तरं तेषां तैजसत्वं वायवीयत्वं जलीयत्वम् एतत् सर्वं केन प्रमाणेन सिद्ध्यति इति सूच्यते निरूप्यते। तत्र रूपज्ञानस्य केनचित् कारणेन भवितव्यं, केनचित् कारणेन इत्यपेक्षया केनचित् करणेन इति पाठः युज्यते। यदा करणत्वेनैव सिद्धिः, इन्द्रियस्य सिद्धिः करणत्वेन सिद्धिः वक्तव्या। रूपज्ञानस्य केनचित् करणेन भवितव्यम् इति सामान्येन सिद्धौ दीपादितेजसः एव रूपज्ञानहेतुत्वदर्शनात् तैजसं चक्षुः कल्प्यते। किमुक्तं? प्रथमतः इन्द्रियम् इति किञ्चित् सिद्ध्यति इति वक्तव्यं। तत्र किं मानम् इति चेत् रूपादिज्ञानस्य केनचित् करणेन भवितव्यम् इति। रूपज्ञानं किञ्चित् करणकं कार्यत्वात् घटवत् इत्यनुमानम्। एवञ्च यत्र यत्र कार्यत्वं तत्र किञ्चित् करणकत्वम् इति व्याप्तिरस्ति। रूपज्ञाने अपि कार्यत्वमस्ति, तस्मात् किञ्चित् करणकत्वं सिद्ध्यति। अनेन अनुमानेन सामान्यतः सिद्धौ रूपज्ञाननिरूपितकरणत्वेन रूपेण किञ्चित् कश्चित् पदार्थः सिद्ध्यति, तदेव इन्द्रियम् इति अस्माभिः चक्षुरिन्द्रियम् इति वक्तव्यम्। एतावता चक्षुरिन्द्रियं सिद्धं, परन्तु चक्षुरिन्द्रियं किमात्मकम् इति तु न ज्ञायते। तदानीम् उच्यते दीपादितेजसः एव रूपज्ञानहेतुत्वदर्शनात् तैजसं चक्षुः कल्प्यते। तेजः पदार्थः रूपज्ञाने हेतुः इति दृश्यते। रूपज्ञानहेतुत्वं दीपादितेजसि लोके सिद्धमस्ति इति कृत्वा अत्रापि रूपग्राहकमिन्द्रियं रूपज्ञानकरणत्वेन सिद्धं यत् चक्षुरिन्द्रियं तदपि तैजसमेव इति कल्प्यते इति अर्थः। एवञ्च दीपादितेजस एव रूपज्ञानहेतुत्वदर्शनात् तैजसं चक्षुः कल्प्यते इति पङ्क्तिरस्ति। चक्षुः कल्प्यते इति न, चक्षुः पूर्वमेव कल्पितं नाम अनुमितम्। इदानीं चक्षुः तैजसं कल्प्यते, चक्षुषः तैजसत्वम् अनुमीयते इत्यर्थः। तथा रसज्ञानस्यापि कारणकल्पनायां रसव्यञ्जकत्वम् अपामेव शुष्कवस्तुषु दृष्टम् इति रसनम् आप्यतया कल्प्यते। तुल्यरीत्या योजनीयम्। रसज्ञानस्य प्रथमतः कारणत्वेन रूपेण, कारणं नाम कारणविशेष, कारणमिति शब्द एव ग्रन्थकारैः प्रयुज्यते, अस्तु तथैव भवतु। रसज्ञानस्यापि कारणकल्पनायां रसव्यञ्जकत्वम् अपामेव इत्युक्ते प्रथमतः रसज्ञानं किञ्चित् करणकम् इति अनुमानेन रसनेन्द्रियं सिद्ध्यति। रसज्ञानं किञ्चित् करणकम् इत्यनुमानेन रसनेन्द्रियं सिद्ध्यति। तच्च रसनेन्द्रियं सिद्धं रसनेन्द्रियम् आप्यं नाम जलीयम् इति पश्चात् निश्चीयते। कथं निश्चीयते इति वदति। रसव्यञ्जकत्वम् अपामेव दृष्टं लोके। तत्र जलसंस्पर्शं विना, जलसम्बन्धं विना रसाभिव्यक्तिर्न दृश्यते। शुष्कवस्तुषु तत्र शुष्कः कश्चन पदार्थः रसनेन्द्रिये स्थाप्यते चेत्
तत्र प्रथमतः तत्र जलसम्बन्धो भवति। यदि जलसम्बन्धो न जायते तर्हि तस्य रसः न अनुभवितुं शक्यते इति लोके अनुभूतं। तस्मात् शुष्कवस्तुषु अपामेव रसाभिव्यञ्जकत्वं दृष्टम्। अभिव्यञ्जकत्वं नाम ज्ञानजनकत्वमेव। तस्मात् रसनेन्द्रियमपि रसज्ञानजनकत्वेन क्लुप्तं रसनेन्द्रियं तदपि आप्यमेव जलीयमेव इति कल्प्यते, नाम अनुमीयते अथवा अर्थापत्या निश्चीयते। एवं चन्दनगतपार्थिव निम्बत्वगनुलेपनस्य गन्धाभिव्यञ्जकत्वदर्शनात् गन्धाभिव्यञ्जकत्वेन कल्प्यमानं घ्राणं पार्थिवं भवति। घ्राणेन्द्रियं पार्थिवं भवति। प्रथमतः घ्राणेन्द्रियं सिद्ध्यति गन्धज्ञानकरणत्वेन रूपेण घ्राणेन्द्रियम् अनुमीयते आदौ, अनन्तरम् अनुमितं तत् घ्राणेन्द्रियं पार्थिवम् इति च अनुमीयते। तत् कथम् अनुमीयते इति वदति। चन्दनगतपार्थिवनिम्बत्वगनुलेपनस्य चन्दने चन्दनस्य गन्धः कदा अभिव्यज्यते इत्युक्ते निम्बत्वक् निम्बवृक्षस्य त्वचा यदा अनुलेपनं क्रियते तदा तत्र गन्धाभिव्यक्तिः अस्ति इति लोके दृश्यते। इति गन्धाभिव्यञ्जकत्वदर्शनात् गन्धाभिव्यञ्जकत्वेन कल्प्यमानं घ्राणमपि पार्थिवम् इति पार्थिवम् इन्द्रियं पृथ्वीभूतकार्यम् इति ज्ञायते। इदं सर्वं नैयायिकानामपि सम्मतमेव। एवमेव तेपि कल्पयन्ति। केवलं साङ्ख्यानां न सम्मतं। साङ्ख्यास्तु इन्द्रियाणाम् आहङ्कारिकत्वं वदन्ति, अहङ्कारजन्यत्वम्। अहङ्कार इति कश्चन पदार्थः 25 तत्त्वेषु अन्तर्गतः। तज्जन्यत्वम् इन्द्रियाणां वदन्ति, भौतिकत्वं न वदन्ति। अन्ये सर्वेपि दार्शनिकाः प्रायेण इन्द्रियाणां भौतिकत्वमेव वदन्ति। प्रायेण इति न, सर्वेपि तथैव वदन्ति। योगिनोपि साङ्ख्यानां मार्गम् अनुसरन्ति, परन्तु अन्ये सर्वेपि भौतिकत्वं वदन्ति, इत्युक्ते भूतकार्यत्वं वदन्ति। वेदान्तिनस्तु अपञ्चीकृतभूतकार्यत्वम् इति एकं विशेषं तत्र दर्शयन्ति तावदेव, अन्यत् सर्वं तुल्यम्। एवञ्च घ्राणेन्द्रियस्य पार्थिवत्वम् एवं सिद्ध्यति। अनन्तरं व्यजनपवनस्य च अङ्गसङ्गि सलिल स्पर्शाभिव्यञ्जकत्वदर्शनात् स्पर्शोपलम्भकस्य त्वगिन्द्रियस्य वायवीयत्वं कल्प्यते। लोके अङ्गसङ्गि सलिल स्पर्शाभिव्यञ्जकत्वं व्यजनपवने सति व्यजनेन यदा इदं क्रियते तदानीं पवनः आगच्छति। तदानीम् अङ्गे शरीरे यदि सलिलं नाम जलम् अस्ति तद्गतं शैत्यं सम्यक् अनुभूयते। शरीरे प्रागेव सलिलमस्ति, तेन सह वायुसम्बन्धोऽपि यदा भवति तदानीं तत्र सलिले विद्यमानं शैत्यं सम्यक् शरीरे अनुभूयते खलु। तदेव उच्यते व्यजनपवनस्य। पवनो नाम मारुतः, वायुः। व्यजनस्य यः पवनः वायुः सः किं करोति? अङ्गसङ्गि सलिल स्पर्शाभिव्यञ्जनं करोति। अङ्गसङ्गि सलिल स्पर्शाभिव्यञ्जकत्वदर्शनात् स्पर्शोपलम्भकस्य त्वगिन्द्रियस्यापि वायवीयत्वमेव। स्पर्शोपलम्भकत्वेन स्पर्शज्ञानहेतुत्वेन सिद्धं यत् त्वगिन्द्रियं तत् वायवीयम् इत्यपि अनुमीयते। इतः परं श्रोत्रेन्द्रियस्य विषये, श्रोत्रेन्द्रियं किं नाम? श्रोत्रेन्द्रियम् आकाश एव। तत्र कश्चन भेदः कः इत्युक्ते आकाशजन्यम् इति न वक्तव्यम्। अन्यत् सर्वं पार्थिवम्। अत्र तु पार्थिवं नाम पृथिवीकार्यम् इत्यर्थः। श्रोत्रेन्द्रियं तु आकाशकार्यम् इति नोच्यते, किन्तु आकाशात्मकमेव। यतः आकाशस्य द्रव्यान्तरजनकत्वं नास्ति, द्रव्यान्तर आरम्भकत्वं नास्ति। अतः आकाश एव श्रोत्रेन्द्रियमिति इदमपि नैयायिकाः अपि तथैव वदन्ति। कर्णशष्कुल्य अवच्छिन्नं नभः श्रोत्रम् इत्येव वदन्ति। तत्र इदानीं श्रोत्रेन्द्रियस्य आकाशात्मकत्वं कथं सिद्ध्यति इति पृष्टे पूर्वोक्तरीत्या निरूपयितुं न शक्यते। पूर्वं यया पद्धत्या अन्येषां सर्वेषां चतुर्णाम् इन्द्रियाणां तत्तत् कार्यत्वं निर्णीतम्। इदानीं जलस्य स्पर्शः वायुना अभिव्यज्यते, तस्मात् स्पर्शाभिव्यञ्जकत्वेन सिद्धम् इन्द्रियं वायवीयमिति सिद्ध्यति। तद्वत् आकाशेन लोके
स्पर्शः नाम शब्दः अभिव्यज्यते इति किञ्चित् विशिष्य अस्माभिः न ज्ञातुं शक्यते। तस्मात् पूर्वोक्तरीत्या यद्यपि कल्पयितुं न शक्यते तथापि परिशेषन्यायेन तत् सिद्ध्यति तदपि सिद्ध्यति इति वदति। पश्यतु, ग्राहकतया कल्प्यस्य श्रोत्रस्य तु परिशेषाद् आकाशात्मकत्वं, परिशेषादेव आकाशात्मकत्वं। शब्दग्राहकतया कल्प्यस्य श्रोत्रेन्द्रियस्य इत्युक्ते शब्दज्ञानं किञ्चित् करणकं कार्यत्वात् इत्यनुमानेन शब्दग्राहकतया श्रोत्रेन्द्रियं सिद्ध्यति। ततः परम् इदं श्रोत्रेन्द्रियं किमात्मकं, किं स्वरूपम् इति ततः परं जिज्ञासा भवति। तदानीम् आकाशात्मकमेव इति निश्चीयते। तत्र आकाशात्मकत्वे किं प्रमाणम् इति पृष्टे अन्यत् किमपि प्रमाणं नास्ति, परिशेषात्, परिशेषादित्येव। कथं परिशेषात् सिद्ध्यति इत्युक्ते तदेव परिशेषम् उपपादयति अग्रे। चक्षुरादीनां खलु अन्येन्द्रियारम्भकेण आरब्धत्वं न दृष्टम् इति तेजप्रभृतीनाम् अन्येन्द्रियारम्भकत्वात् तेषां श्रोत्रत्वं न भवति। भूतात्मकत्वमेव च बहिरिन्द्रियाणां दृष्टम् इति अवशिष्टस्य आकाशस्य भूतस्यैव श्रोत्रत्वम् इति। कः अर्थः इति किञ्चित् वक्तव्यम्। पश्यतु, अन्यस्य सर्वस्यापि इन्द्रियस्य भूतात्मकत्वं दृष्टम्। भूतात्मकत्वं नाम तत्र भूतकार्यत्वात् भूतात्मकत्वं। पृथिवी कार्यमपि पार्थिवमेव खलु भवति, भूतात्मकमेव भवति। एवञ्च सर्वेषु इन्द्रियेषु, श्रोत्रेन्द्रियभिन्नेषु सर्वेषु इन्द्रियेषु भूतात्मकत्वं दृष्टम्। चक्षुरिन्द्रियं तैजसं, घ्राणेन्द्रियं पार्थिवम्, एवं रीत्या एकैकमपि इन्द्रियं किञ्चित् भूतात्मकम् इति सिद्धम्। तर्हि तुल्यन्यायेन श्रोत्रेन्द्रियस्यापि भूतात्मकत्वम् अवश्यं वक्तव्यम् इति प्रथमतः निश्चीयते। किं भूतं तर्हि अवशिष्यते? आकाश एव अवशिष्यते, अन्यत् किमपि न अवशिष्यते। तदा अस्माभिः प्रष्टुं शक्यते, अन्यानि भूतान्यपि सन्ति किल, तद्भवतु तर्हि श्रोत्रेन्द्रियं तैजसम् इत्युच्यताम्, अथवा श्रोत्रेन्द्रियं वायवीयम् इत्युच्यताम्, श्रोत्रेन्द्रियं पार्थिवम् इत्युच्यताम्। न, तदपि नोच्यते। किमर्थम् इत्युक्ते अन्येन्द्रियारम्भकस्य अन्येन्द्रियारम्भकत्वं नैव दृष्टम्। इत्युक्ते तेजोभूतं चक्षुरिन्द्रियं चक्षुरिन्द्रियस्य आरम्भकम्, तदेव तेजोभूतम् अन्यदपि इन्द्रियम् आरभते इति न दृष्टं खलु। एकं भूतम् एकस्य इन्द्रियस्य आरम्भकं चेत् तदेव भूतं पुनः अन्यस्यापि इन्द्रियस्य आरम्भकम् इति नैव दृष्टम्। तर्हि एकैकस्य भूतस्य एकैक इन्द्रियारम्भकत्वम् इत्यपि नियमः दृश्यते। तर्हि किं भवति, अन्येन्द्रियारम्भकस्य भूतस्य श्रोत्रेन्द्रियारम्भकत्वं वक्तुं न शक्यते। इदानीं श्रोत्रेन्द्रियस्य तैजसत्वमस्तु इति पृष्टे किं वक्तव्यं, न भवति। यतः तेजः तेजोभूतं चक्षुरिन्द्रियारम्भकं, तर्हि अन्येन्द्रियारम्भकत्वं तेजोभूते क्लुप्तम् इति स्थिते तदेव तेजोभूतं पुनः अन्यस्यापि इन्द्रियस्य आरम्भकं भवतु इति वक्तुं न शक्यते। यतः अन्येन्द्रियारम्भकस्य अन्येन्द्रियारम्भकत्वं न दृष्टम्। तर्हि एतावत्पर्यन्तं भूतानां मध्ये कस्यापि इन्द्रियस्य आरम्भकत्वेन अक्लुप्तं भूतं किं वर्तते, आकाशमेव वर्तते। अन्यस्य सर्वस्यापि भूतस्य किञ्चित् किञ्चित् इन्द्रियारम्भकत्वं जातं, तर्हि परिशेषात् आकाशमेव अस्ति इति कृत्वा आकाशस्यैव श्रोत्रेन्द्रिय आरम्भकत्वम् इति वक्तुं न शक्यते। यतः आकाशेन्द्रियस्य द्रव्यान्तर आरम्भकत्वं नास्ति इति कृत्वा श्रोत्रेन्द्रियात्मकत्वम्, एवञ्च श्रोत्रेन्द्रिय आरम्भकत्वं वा नाम भूतात्मकत्वं वा आरब्धत्वं वा वक्तव्यम्। इन्द्रियस्य भूतात्मकत्वम् अथवा भूतारम्भकत्वम्, तर्हि भूतात्मकत्वमेव वक्तव्यम्। इदानीं श्रोत्रेन्द्रियस्य आकाश आरब्धत्वं वक्तुं न शक्यते इति कृत्वा आकाशात्मकत्वं कल्प्यते इत्येवं रूपेण कल्पनाप्रकारः। इत्युक्ते अनुमानमेव वक्तव्यम्। श्रोत्रेन्द्रियम् आकाशात्मकम्, अनुमानम् उच्यते मया। श्रोत्रेन्द्रियम् आकाशात्मकम्, अन्येन्द्रियारम्भकभूतानारब्धत्वे सति भूतात्मकत्वात्। अन्येन्द्रियारम्भकभूत अनारब्धत्वे सति अन्येन्द्रियारम्भकभूत अनारब्धत्वे सति भूतात्मकत्वात्
इति हेतुः वक्तव्यः, व्यतिरेकव्याप्तिः वक्तव्या भविष्यति। तत्र श्रोत्रेन्द्रियम् अन्येन्द्रियारम्भकभूतानारब्धम् इन्द्रियत्वात्, श्रोत्रेन्द्रियं भूतात्मकम् इन्द्रियत्वात् चक्षुरादिवत् इति हेतुसिद्ध्यर्थं पुनः अनुमानद्वयं वक्तव्यम्। एवञ्च अनुमानत्रयम् अपेक्षते। श्रोत्रेन्द्रियम् आकाशात्मकम् अन्येन्द्रियारम्भक भूत अनारब्धत्वे सति भूतात्मकत्वादित्येकम् अनुमानं। तस्मिन् अनुमाने अन्येन्द्रियारम्भक भूतानारब्धत्वं भूतात्मकत्वम् इति अंशद्वयं हेतौ वर्तते। तदुभयं प्रत्येकं साधनीयं। तथा च श्रोत्रेन्द्रियम् अन्येन्द्रियारम्भक भूत अनारब्धम् इन्द्रियत्वात्, यत्र यत्र इन्द्रियत्वं चक्षुरादिषु तत्र अन्येन्द्रियारम्भक भूतारब्धत्वं नास्ति इति दृष्टम्। एवमेव श्रोत्रेन्द्रियं भूतात्मकम् इन्द्रियत्वात् चक्षुरादिवत्, चक्षुरादिषु भूतात्मकत्वमस्ति अथवा भूतारब्धत्वमस्ति, भूतारब्धत्वं वा भूतात्मकत्वं वा अस्ति इन्द्रियत्वात् इत्येवम् अनुमानत्रयं तत्र विवक्षितमस्ति। तथा च परिशेषन्यायेन श्रोत्रेन्द्रियम् आकाशात्मकम् इति सिद्ध्यति इति अभिप्रायः। पुनः पङ्क्तिं पठामि। चक्षुरादीनां खलु अन्येन्द्रियारम्भकेण आरब्धत्वं न दृष्टम् इति तेजः प्रभृतीनाम् अन्येन्द्रियारम्भकत्वात् तेषां श्रोत्रत्वं न भवति। भूतात्मकत्वमेव च बहिरिन्द्रियाणां दृष्टम् इति अवशिष्टस्य आकाशस्य भूतस्यैव श्रोत्रत्वम् इति। तत्र बहिरिन्द्रियाणाम् इति विशिष्य उक्तम्, यतः मनः तथा नास्ति किल। तस्मात् मनसः भूतात्मकत्वं नास्ति, मनसः जन्यत्वमेव नास्ति। अतः बहिरिन्द्रियेषु क्लुप्ता व्याप्तिः इयं वर्तते। श्रोत्रेन्द्रियमपि बहिरिन्द्रियं, बहिरिन्द्रियं नाम बहिर्विद्यमानम् इन्द्रियम् इति न, बहिर्विद्यमानानां विषयाणां ग्राहकम् इन्द्रियं, साक्षात् ग्राहकम् इन्द्रियम्। अनन्तरं तार्किकास्तु शब्दस्य आकाशगुणत्वात् तद्ग्राहकस्य श्रोत्रस्य आकाशत्वम् इति साधयन्ति। तार्किकाः कथं साधयन्ति इत्युक्ते शब्दः आकाशस्य गुणः, आकाशगुणत्वात् तद्ग्राहकस्य श्रोत्रस्यापि आकाशत्वम् इति साधयन्ति। शब्दग्राहकम् इन्द्रियम् इत्युक्ते गन्धाश्रय पृथिव्या, तत्र गन्धग्राहकम् इन्द्रियं गन्धाश्रय पृथिव्यात्मकं भवति। तर्हि शब्दग्राहकम् इन्द्रियं शब्दाश्रय आकाशात्मकं भवति। तुल्यन्यायेन कल्प्यते इत्यर्थः। तार्किकैः किं क्रियते पश्यन्तु। तार्किकाणामपि सिद्धान्तः अयमेव, श्रोत्रेन्द्रियम् आकाशात्मकम् इति। परन्तु श्रोत्रेन्द्रियस्य आकाशात्मकत्वं कथं साधयन्ति इत्यत्र कश्चन विशेषः। कथं साधयन्ति? शब्दस्य आकाशगुणत्वात् इति। शब्दः आकाशस्य गुणो भवति। अस्तु, शब्दः आकाशस्य गुणो भवतु, तेन शब्दग्राहकम् इन्द्रियम् आकाशः इति कथं सिद्ध्यति इति चेत् ते वदन्ति, पश्यतु, गन्धग्राहकमिन्द्रियं घ्राणेन्द्रियं खलु। तर्हि गन्धग्राहकस्य घ्राणेन्द्रियं पार्थिवं खलु। तत् कथं सिद्ध्यति इत्युक्ते गन्धग्राहकम् इन्द्रियं गन्धाश्रय पृथिव्यात्मकं, गन्धग्राहकम् इन्द्रियं पार्थिवम् इति कथं कल्पनीयम् इत्युक्ते गन्धः यत्र वर्तते पृथिव्यां वर्तते। गन्धाश्रय पृथिव्यात्मकत्वं कस्य अस्ति? घ्राणेन्द्रियस्य अस्ति। तद्वदेव शब्दग्राहकस्य श्रोत्रेन्द्रियस्यापि शब्दाश्रय आकाशात्मकत्वम् अस्ति। एवं रूपेण ते आकाशात्मकत्वं साधयन्ति। तदिदानीम् अस्माभिः त्यज्यते, मीमांसकैः तत् त्यज्यते। किमर्थं त्यज्यते इत्युक्ते रीतिस्तु समीचीना, परन्तु शब्दस्य गुणत्वं नाङ्गीक्रियते। मीमांसकमते शब्दः द्रव्यं, वर्णात्मकशब्दः द्रव्यम् इति उच्यते। ध्वन्यात्मकशब्दस्तु द्रव्यं न, वर्णात्मकशब्दः द्रव्यम् इति मीमांसकमतं वर्तते। गकारः ककारः इति उच्यते किल, गकारः इति एकं द्रव्यं, गुणो न। एवं रीत्या तेषां कल्पनमस्ति। तत् कथम् इत्यादिकं तु इदानीं न प्रष्टव्यम्, यतः अग्रे मेयभागे अस्य निरूपणं वर्तते, तत्रैव पठनीयम्। एवञ्च गुणत्वं स्वीकृत्य, शब्दस्य आकाशगुणत्वं स्वीकृत्य खलु तार्किकाः इत्थं कल्पयन्ति। अस्माभिस्तथा कल्पयितुं न शक्यते, अतः शब्दस्य गुणत्वमेव न स्वीक्रियते इति कृत्वा तार्किकाणां रीतिः त्यज्यते इति उक्तम्। ततः परं मनस्तु सुखाद्यपरोक्षज्ञानसाधन इन्द्रियत्वेन कल्प्यते। तद् तार्किकैरुक्तरीत्या सुखाद्यपरोक्षसाधनं
सुखादिप्रत्यक्षसाधनम् इन्द्रियं मनः। तर्हि सुखाद्यपरोक्षज्ञानसाधन इन्द्रियत्वेन सुखाद्यपरोक्षज्ञानं किञ्चित् करणकं कार्यत्वात् इत्येवं रूपेण अनुमानेन मनः इति अन्यदेकम् इन्द्रियम् अन्तरिन्द्रियं कल्प्यते। तस्य च विभुत्वं साधयिष्यते। मनः विभु इति पूर्वमेव उक्तं, तच्च अग्रे पुनः प्रमेयपरिच्छेदे साधयिष्यते। एवं च यद्यपि मनसः विभुत्वमस्ति तथापि शरीरावच्छिन्नस्यैव तस्य इन्द्रियत्वम् इति तत्प्रदेशे एव कार्याणि करोति इदमपि पूर्वमेव उक्तम्। यद्यपि विभु वर्तते तथापि शरीरावच्छिन्नस्यैव तस्य इन्द्रियत्वम्। मनः इन्द्रियत्वेन रूपेण शरीरावच्छेदेनैव तस्य इन्द्रियत्वमस्ति। इन्द्रियत्वं नाम सुखादिप्रत्यक्षसाधनत्वं तत्तु शरीरावच्छेदेनैव वर्तते इति कृत्वा तत्प्रदेशे शरीरप्रदेशे एव कार्याणि करोति। तस्मात् बहिः अस्वतन्त्रं मनः। रूपादिज्ञानेष्वपि तत् चक्षुरादिपरतन्त्रं प्रवर्तते एव। अन्तरेव कार्यं करोति इत्युक्ते बाह्यस्य रूपस्य ग्रहणे मनसः उपयोगो नास्ति वा? अस्ति, स्वातन्त्र्येण तु नास्ति। चक्षुरादिसापेक्षम् इत्युक्ते चक्षुः विषये सन्निकृष्टं यदि भवति, रूपादिषु सन्निकृष्टं यदि भवति, तर्हि चक्षुस्सन्निकृष्टं मनः तत्र रूपज्ञानजननाय सहकारी भवति। रूपादिज्ञानेष्वपि तत् चक्षुरादिपरतन्त्रं प्रवर्तते एव। चक्षुरादिसहकारितया इत्यर्थः। चक्षुरादिपरतन्त्रत्वं नाम चक्षुरादिसहकारित्वेन प्रवर्तते, स्वातन्त्र्येण तु न प्रवर्तते। अनुमानादिष्वपि लिङ्गादिसहायम् इति स्थितिः। मनस्तु बहिर्विषयेषु प्रवर्तते इत्युक्ते केवलं चक्षुरिन्द्रियस्यैव सहकरोति इति न, अनुमानप्रमाणस्यापि सहकरोति, शब्दप्रमाणस्यापि सहकरोति, सर्वस्यापि अन्यस्य प्रमाणस्य मनस्साहाय्यं तु अस्ति एव इति तु ज्ञातव्यं। सर्वत्र सहकारित्वमस्ति। तावत्पर्यन्तं जातम्। अत्र चक्षुश्रोत्रयोः प्राप्यकारित्वे विवादः अस्ति इति तयोरपि बहिरिन्द्रियत्वात् त्वगादिवत् प्राप्यकारित्वं साधनीयम् इति। प्राप्यकारित्वम् अप्राप्यकारित्वम् इति कश्चन विभागः बौद्धैः क्रियते। चक्षुश्रोत्रयोः प्राप्यकारित्वे विवादः अस्ति। केषां विवादः अस्ति? बौद्धानां विवादः अस्ति। बौद्धाः किं वदन्ति इत्युक्ते सर्वेषाम् इन्द्रियाणां प्राप्यकारित्वं नास्ति, चक्षुरिन्द्रियस्य श्रोत्रेन्द्रियस्य च प्राप्यकारित्वं नास्ति इति वदन्ति। अन्येषाम् इन्द्रियाणां प्राप्यकारित्वं चक्षुश्रोत्रयोः प्राप्यकारित्वं नास्ति इति बौद्धानाम् आक्षेपः वर्तते। किं नाम प्राप्यकारित्वम् इत्युक्ते विषयसम्बद्धं सत् विषयग्राहकत्वम्। अस्माकं तु मते, अस्माकं मते इति न, नैयायिकमतेपि सर्वेषाम् इन्द्रियाणां प्राप्यकारित्वम् अस्ति एव। सर्वमपि इन्द्रियं प्राप्य करोति, विषयसन्निकृष्टं सदेव विषयग्रहणं करोति। प्राप्यकारित्वम् इति शब्दं श्रुत्वा केषाञ्चित् भ्रान्तिरस्ति, इन्द्रियं विषयदेशं गच्छति इति। तथा नियमो न। प्राप्यकारित्वं वक्तुम् इन्द्रियस्य विषयदेशपर्यन्तं गमनम् इति तु नियमो न। कदाचित् विषयः इन्द्रियदेशम् आगच्छति, कदाचित् इन्द्रियं विषयदेशं गच्छति। उभयतापि प्राप्यकारित्वम् उपपादयितुं शक्यते। इत्युक्ते चक्षुरिन्द्रियं विषयदेशं गत्वा विषयं प्राप्य विषयज्ञानं सम्पादयति। श्रोत्रेन्द्रियं तु विषयदेशं न गच्छति, किन्तु विषयः शब्दः श्रोत्रेन्द्रियं प्रति आगच्छति, तदानीमपि प्राप्यकारित्वमस्ति एव। अतः प्राप्यकारित्वम् इत्यस्य कोऽर्थः अर्थसन्निकृष्टं सत् अर्थज्ञानजनकत्वम् इति। अर्थसन्निकर्षो नाम अर्थसम्बन्धः। अर्थसम्बन्धस्तु उभयथापि सिद्ध्यति। इन्द्रियस्य विषयदेशगमनेनापि सिद्ध्यति, विषयस्य इन्द्रियदेशे आगमनेनापि सिद्ध्यति। उभयथापि प्राप्यकारित्वं निरूपयितुं शक्यते। वेदान्तिनस्तु श्रोत्रेन्द्रियस्यापि विषयदेशगमनम् इच्छन्ति, परिभाषायां स्पष्टम्। एवं रीत्या तत्र सर्वेपि दार्शनिकाः बौद्धभिन्नाः सर्वेपि सर्वेषाम् इन्द्रियाणां प्राप्यकारित्वं वदन्ति, परन्तु बौद्धाः चक्षुरिन्द्रियस्य श्रोत्रेन्द्रियस्य च प्राप्यकारित्वं न अङ्गीकुर्वन्ति, तत्र विवादं कुर्वन्ति। तर्हि किं कर्तव्यं? बौद्धान् प्रति अनुमानप्रयोगेण तत् साधनीयम्। तदुच्यते प्राप्यकारित्वे विवादोऽस्ति इति तयोरपि बहिरिन्द्रियत्वात्
त्वगादिवत् प्राप्यकारित्वं साधनीयं यद्यद् बहिरीन्द्रियं बहिरीन्द्रियत्वादेव हेतुना प्राप्यकारित्वं साधनीयं श्रोत्रेन्द्रियं चक्षुरिन्द्रियं च प्राप्यकारी इन्द्रियत्वात् बहिरीन्द्रियत्वात् इति हेतुना साधनीयम् अस्तु ततश्च चक्षुषः पृथुतर पृथिवीधरादिदर्शनात् पृथ्वग्रत्वमपि तेजस्वभावसिद्धम् आश्रयणीयम् इति अस्माभिः आश्रयणीयम् इत्यर्थः किमुच्यते पृथ्वग्रत्वं चक्षुरिन्द्रियं तेज एव तस्य तेजसः अग्रं किं भवति कदाचित् सूक्ष्मं भवति कदाचित् विस्तृतं भवति यत् गृह्यते तदनुसारेण भवति इत्यर्थः यदा चक्षुरिन्द्रियम् उद्घाट्य पर्वतः दृश्यते महान् पर्वतः दृश्यते तर्हि महान् पर्वतः इति दृश्यते तर्हि चक्षुरिन्द्रियद्वारा गतम् इदं तेजः पर्वते यावन्तः प्रदेशाः तेन गृह्यन्ते तेषु प्रदेशेषु व्याप्नोति इति वक्तव्यं यथा अस्माकं सकाशे करदीपः अस्ति चेत् करदीपस्य प्रकाशः कथं गच्छति एवं गच्छति यदा आरम्भकाले सूक्ष्मं भवति दूरं दूरं यदा गच्छति तदा एवं विस्तारः अधिको भवति एवं रीत्या चक्षुरिन्द्रियस्यापि स्वभावो वर्तते इति अवगन्तव्यं तदेव उच्यते ततश्च चक्षुषः पृथुतर पृथिवीधरादिदर्शनात् पृथिवीधरो नाम पर्वतः भूधरः इत्युच्यते पर्वतः कीदृशः पृथुतरः विस्तृतः इत्यर्थः पृथुतर पृथिवीधरादिदर्शनात् दर्शनं क्रियते खलु चक्षुरिन्द्रियेण तदा पृथ्वग्रत्वं नाम विस्तृताग्रत्वं तेजः विस्तृतं भवति पर्वतदेशं प्राप्नुवत् तेजः विस्तृतं भवति इत्यवगन्तव्यं पृथ्वग्रत्वमपि तेजस्वभावसिद्धम् आश्रयणीयं तेजसः सः स्वभावः यथा लोकेपि स्वभावः इति कथं ज्ञायते तदर्थमेव मया करदीपदृष्टान्तः उक्तः करदीपस्य स्वभावः तथा अस्ति आरम्भकाले स्वल्पपरिमाणं भवति यदा अग्रे दूरं दूरं गच्छति विस्तृतं भवति तद्वदेव चाक्षुषं तेजः अपि तथैव इत्यङ्गीकर्तव्यम् तथा उन्मीलनक्षणे एव दूरतर शनैश्चरादिदर्शनात् व्याप्यावस्थितेन बाह्यतेजसा निर्गमनसमये एव एकीभावः कल्पनीयः इदमेकं नूतनं कल्पनम् इदम् अन्यैः नाङ्गीक्रियते मीमांसकैरेव उच्यते किं पश्यतु यदा चक्षुरिन्द्रियम् उद्घाट्यते झटित्येव दूरे बहुदूरे विद्यमानं ध्रुवनक्षत्रादिकं दृश्यते आदित्यः चन्द्रश्च दृश्यते झटित्येव एकेन क्षणेन आदित्यः दृश्यते आदित्यः कियति दूरे वर्तते इत्यालोचयतु बहु दूरे वर्तते तर्हि इदानीं चक्षुस्सन्निकर्षः अस्ति इति वक्तव्यम् आदित्येन सह चक्षुस्संयोगः वर्तते इति वक्तव्यं चक्षुस्संयोगः कथं वक्तव्यः इत्युक्ते चाक्षुषं तेजः चक्षुरिन्द्रियाद् आरभ्य सूर्यदेशपर्यन्तं गतः इति वक्तव्यं तत्र गत्वा खलु संयोगो भवति चक्षुरिन्द्रियम् अत्रैव स्थितं चेत् सूर्यतेजसा सह सूर्येण सह संयोगो न भवति अत एव बौद्धाः किं कुर्वन्ति चक्षुरिन्द्रियं तावत् दूरं गन्तुं न प्रभवति तस्मात् तस्य चक्षुरिन्द्रियस्य प्राप्यकारित्वं मास्तु इति वदन्ति तदिदानीं त्यक्तं चक्षुरिन्द्रियस्यापि प्राप्यकारित्वं वक्तव्यम् आदित्यः दृश्यते आदित्यः विषयः सः चक्षुरिन्द्रियं प्रति नागच्छति स्वस्थाने तिष्ठति तर्हि किं कर्तव्यं चक्षुरिन्द्रियेणैव तत्र गन्तव्यं कथं गच्छति भो तावत् दूरं क्षणमात्रेण गच्छति इति स्वीकर्तुं शक्यते वा न स्वीकर्तुं शक्यते तादृशस्वभावः चक्षुरिन्द्रियस्य न कल्पयितुं शक्यते इति मन्यन्ते एते तर्हि कथं चक्षुरिन्द्रियस्य झटिति ग्रहणं कथम् इत्युक्ते एवं कुर्वन्ति आलोकः खलु अभिव्यञ्जकः विषयाभिव्यञ्जकः अयञ्च आलोकः बहिः सर्वत्र वर्तते चक्षुरिन्द्रियं किं करोति इत्युक्ते उद्घाटनमात्रेण बाह्येन तेजसा सह तादात्म्यं प्राप्नोति चाक्षुषं तेजः चक्षुषः उद्घाटनक्षणे एव बहिरागत्य बहिर्विद्यमानेन तेजसा सह तादात्म्यं प्राप्नोति बहिर्विद्यमानं यत् तेजः तस्य प्रागेव आदित्यमण्डलेन सह सम्बन्धो वर्तते तर्हि चाक्षुषं तेजः बहिः विद्यमानेन तेजसा सह तादात्म्यं प्राप्तं चेत् इदानीं तस्य तेजसः सूर्यमण्डलेन सह अपि सम्बन्धो वर्तते इति कृत्वा इदानीं एवं रीत्या सम्बन्धः संयोगः जातः इति कल्पयितुं शक्यते इत्येकं कल्पनं कृतं
पश्यन्तु तथा उन्मीलनक्षणे एव दूरतर शनैश्चरादिदर्शनात् व्याप्यावस्थितेन बाह्यतेजसा निर्गमनसमये एव एकीभावः कल्पनीयः। कस्य? चक्षुरिन्द्रियस्य। चाक्षुषस्य तेजसः बाह्येन तेजसा सह एकीभावः, ऐक्यम्, अभेदः कल्पनीयः। तर्हि उपपादयितुं शक्यते इति एका कल्पना। न च बाह्यतेजसः सकलव्यापित्वात् केरळेभ्योऽपि गङ्गादर्शनप्रसङ्गः। पश्यतु, केरळशब्दः आगतः, अनेन ज्ञायते अयं ग्रन्थकर्ता केरळीयः इति, अन्यथा केरळशब्दः नैव लिख्यते, अवश्यं ज्ञायते। तस्मात् केरळे उपविश्य लिखन्ति। इदम् आपत्तिः का? पश्यतु, भवता किमुक्तं? चक्षुरिन्द्रियं बहिरागमनमात्रेण बाह्येन तेजसा सम्बन्धम् ऐक्यं प्राप्नोति, तथा च बाह्यं तेजः बाह्यं तेजः सूर्यमण्डलेन सह सम्बद्धं वर्तते, तस्मात् सूर्यमण्डलमपि झटिति पश्यति इत्युक्तं। तदा शङ्का भवति, बाह्यं तेजः लोके सर्वत्र व्याप्तं खलु? सर्वत्र व्याप्तमस्ति, तर्हि केरळे उपविश्य चक्षुरुन्मीलनमात्रेण गङ्गादर्शनं स्यात्। काश्यां विद्यमाना गङ्गा द्रष्टुं शक्येत इति शङ्का। न च बाह्यतेजसः सकलव्यापित्वात् केरळेभ्योऽपि गङ्गादर्शनप्रसङ्गः। तत्र प्रश्नः समीचीनः, तस्य समाधानं किञ्चिदिव स्वाभाविकम् इति न भाति। समाधानं किं क्रियते? अदृष्टोपगृहीतेनैव आलोकभागेन एकीभावात् इति। अदृष्टं तत्र नियामकं भवति इति। अदृष्टं नियामकं भवति इत्युक्ते अदृष्टस्यापि सहकारित्वमस्ति। तथा च सत्यं भवदुक्तरीत्या केरळे उपविश्य चक्षुरुन्मीलनमात्रेण गङ्गा द्रष्टव्या आसीत्, सामग्री तु वर्तते, परन्तु अदृष्टं नास्ति, तस्मात् गङ्गा न दृश्यते इति। सम्यक् अस्ति वा? सम्यक् नास्ति। किम् इदं कथं खण्डयन्ति, अन्ये कथं खण्डयन्ति इत्युक्ते, भवता अन्ततो गत्वा अदृष्टं स्वीकृत्य व्यवस्था क्रियते चेत्, भोः इन्द्रियमेव न कल्प्यताम्, इन्द्रियमित्येव मास्तु, इन्द्रियं मास्तु, इदानीं रूपदर्शनं जातं, किं कारणम्? अदृष्टम् इत्येव स्यात्। तस्मात् अदृष्टानुसारिणी व्यवस्था अन्ते यदि किमर्थम् आश्रयेत् तर्हि तदेव आदौ आश्रयेताम्, इन्द्रियमेव मास्तु इति उपरि प्रश्नः आपतति। तस्मात् इदं कल्पनं सम्यक् नास्ति इत्येव ममापि भाति, द्रष्टव्यम्। अस्य अन्या काचन उपपत्तिरस्ति वा इति मया न ज्ञायते, न दृश्यते, परन्तु एवमेव वदन्ति मीमांसकाः। तार्किकास्तु तदिदं दूरदर्शनं वेगातिशयात् साधयन्ति। वेगातिशयात् तदेव सम्यक् इत्युक्ते चक्षुरिन्द्रियस्य पृथग्रता भवति स्वभावात् इत्युक्तं खलु, तदेव अत्रापि उच्यताम्। वेगोऽपि भवति, तेजस्वाभाव्यादेव तेजः कियता वेगेन गन्तुं प्रभवति, अत्यन्तं वेगेन गन्तुं प्रभवति इति कृत्वा तेजसः स्वाभाव्यादेव वेगातिशयोऽपि भवति। तस्मात् वेगातिशयादेव झटित्येव तत्र गन्तुं प्रभवति, आदित्यमण्डलं पर्यन्तं गन्तुं चक्षुरिन्द्रियं प्रभवति इति कल्पयतु, तदेव उचितम् इति तार्किकाः वदन्ति। तार्किकास्तु तदिदं दूरदर्शनं वेगातिशयात् साधयन्ति। तद् कथं निराकुर्वन्ति इति पश्यतु। योजनान्तरितेष्वपि शनैश्चरादिषु झटिति दर्शनं वेगमात्रादसम्भाव्यम् इति उपेक्षितमस्माभिः। इत्युक्ते एतेषाम् अत्र मनप्रत्ययो नास्ति। वेगः भवतु चक्षुरिन्द्रिये, कियान् वेगः, कियद्दूरं, तत्र अनन्तयोजना दूरे विद्यमानं शनैश्चरादिकं गृह्यते इत्युक्ते कियद् वेगः भवति चक्षुरिन्द्रियस्य, तावद् वेगः कल्पयितुं न शक्यते इति मीमांसकानाम् आशयः। सत्यं तत्रापि किञ्चित् स्वारस्यमस्ति इति आलोचयामः। अस्तु, एतावता अयं विचारः जातः। एवञ्च चक्षुरादि इन्द्रियाणां स्वभावः निरूपितः। एतानि च चक्षुरादीनि अनुद्भूतरूपस्पर्शत्वात् प्रत्यक्षेण न गृह्यन्ते इति। चक्षुरादीनाम् इन्द्रियाणां प्रत्यक्षयोग्यत्वं नास्ति। तत्र किं कारणम्? अनुद्भूतरूपस्पर्शत्वात्। रूपं तत्र वर्तते, परन्तु उद्भूतं नास्ति। उद्भूतत्वमिति प्रत्यक्षत्वप्रयोजकधर्मविशेषः सः नास्ति, उद्भूतत्वं नास्ति, उद्भूतरूपं नास्ति, उद्भूतस्पर्शो नास्ति।
इति कृत्वा तत्र उद्भूतरूपं नास्ति इति कृत्वा चक्षुषा न गृह्यते, उद्भूतस्पर्शो नास्ति इति कृत्वा त्वगिन्द्रियेण न गृह्यते। द्रव्यग्राहकम् इन्द्रियम् एतद्द्वयमेव खलु, द्रव्यग्राहकम् इन्द्रियं द्वयमेव। एवञ्च तदर्थं तथा लिखितम् अनुद्भूतरूपस्पर्शत्वादिति। चक्षुरिन्द्रियेण ग्राह्यं, चक्षुरिन्द्रियेण किञ्चित् द्रव्यं ग्राह्यं चेत् तत्र उद्भूतरूपम् अपेक्षते, त्वगिन्द्रियेण किञ्चित् द्रव्यं ग्राह्यं चेत् तत्र उद्भूतस्पर्शः अपेक्षते। एतद्द्वयं न भवति चेत् उभाभ्याम् इन्द्रियाभ्यां गृहीतुं न शक्यते इति। एतानि च चक्षुरादीनि अनुद्भूतरूपस्पर्शत्वात् प्रत्यक्षेण न गृह्यन्ते इति कश्चन विशेषः। सिद्धानि इन्द्रियाणि सन्निकर्षस्तु द्विविधः। इतः परं सन्निकर्षविषये विचारः। सन्निकर्षस्तु द्विविधः, द्विविधः सन्निकर्षः मीमांसकमते। तार्किकमते तु वयं जानीमः लौकिकसन्निकर्षाः षड् वर्तन्ते, अलौकिकसन्निकर्षास्तु त्रयः वर्तन्ते। अत्र तु मीमांसकमते अलौकिकसन्निकर्षाः नैव स्वीक्रियन्ते। ज्ञानलक्षणाप्रत्यासत्तिः, सामान्यलक्षणाप्रत्यासत्तिः, योगलक्षणाप्रत्यासत्तिः इत्येतत् सन्निकर्षत्रयमपि मीमांसकैः न अङ्गीक्रियते। लौकिकसन्निकर्षाः अपि षट् सन्निकर्षाः नापेक्ष्यन्ते, किन्तु द्वावेव सन्निकर्षौ संयोगः संयुक्ततादात्म्यं चेति इति एकः पक्षः। संयोगः संयुक्ततादात्म्यम् इति सन्निकर्षद्वयम्। तत्र तादात्म्यम् इति समवायस्थाने द्रव्यग्रहणे संयोगसन्निकर्षः, द्रव्यगतानां गुणानां ग्रहणे संयुक्ततादात्म्यम् इति उच्यते। यतोहि मीमांसकैर्नाम भाट्टैः समवायसम्बन्धो नाङ्गीक्रियते। समवायसम्बन्धस्थाने तादात्म्यसम्बन्धं स्वीकुर्वन्ति। तर्हि किं कर्तव्यं? समवायः इति स्थाने तादात्म्यम् इति वक्तव्यं। तर्हि संयोगः संयुक्ततादात्म्यं चेति द्वौ सन्निकर्षौ इत्युक्तम्। तत्र पृथिव्यप् तेजसां चक्षुस्त्वगिन्द्रियाभ्यां संयोगात् ग्रहणं स्पष्टमस्ति। त्रयाणां ग्रहणं, पृथिव्याः अपां तेजसश्च संयोगेन ग्रहणं, वायोः चक्षुसंयोगेन ग्रहणं भवति, त्वगिन्द्रियेणापि भवति। वायोः त्वक्संयोगात् भवति। वायोः अप्रत्यक्षत्वं तार्किकाः एकदेशिनः वदन्ति, तन्नाङ्गीक्रियते। वायोरपि त्वगिन्द्रियजन्यप्रत्यक्षविषयत्वं मीमांसकाः स्वीकुर्वन्ति। तदेव उक्तं वायोः त्वक्संयोगात् ग्रहणम्। अनन्तरं दिङ्नभस्तमसां दृक्संयोगात् ग्रहणं। मीमांसकमते दिशां प्रत्यक्षत्वमस्ति। दिक् इति द्रव्यमस्ति खलु, दिक् तत् प्रत्यक्षा भवति। नभः आकाशं तदपि प्रत्यक्षं, तमः तदपि प्रत्यक्षम्। एतत् सर्वं तमः इति अतिरिक्तं द्रव्यम् इति अङ्गीकुर्वन्ति मीमांसकाः। तर्हि तत्र सर्वत्र व्यवस्था कर्तव्या। तत्र केन इन्द्रियेण तद् गृह्यते? चक्षुरिन्द्रियेण। तदुक्तं दृक्संयोगात् ग्रहणं। शब्दोऽपि द्रव्यं, नवद्रव्याणि न, 11 द्रव्याणि मीमांसकमते। 11 द्रव्याणि, तार्किकैरुक्तानि द्रव्याणि सर्वाणि स्वीक्रियन्ते। तेन सह तमः, अनन्तरं इदं शब्दश्च, तमः शब्दश्च, शब्दः द्रव्यमिति स्वीकृतम्। एवञ्च 9, 10, 11 द्रव्याणि मीमांसकमते। तर्हि शब्दोऽपि द्रव्यं, द्रव्योः संयोगो भवति इति कृत्वा शब्देपि इन्द्रियसंयोगः वक्तुं शक्यते इति कृत्वा शब्दग्रहणाय अन्यसन्निकर्षो नापेक्षते। तस्मात् शब्दस्य श्रोत्रसंयोगात् ग्रहणम्, आत्मनः मनस्संयोगात् ग्रहणम्। तत् स्पष्टं, तार्किकैर्यथा उच्यते तथैव मनस्संयोगात् आत्मनः ग्रहणम्। अत्र विभुनोरपि आत्ममनसोरजन्यसंयोगसाधनात् संयोगः। तत्र तार्किकाः पृच्छन्ति, विभुद्वयसंयोगो नाङ्गीक्रियते खलु? भवन्मते मनोऽपि विभु, आत्मा अपि विभुः, तर्हि आत्ममनसोः कथं संयोगः इति तार्किकाः अवश्यं पृच्छन्ति। विभुद्वयसंयोगस्य अनङ्गीकारात् इति। तस्य उत्तरमुच्यते, अत्र विभुनोरपि आत्ममनसोः अजन्यसंयोगसाधनात् संयोगः इति। तत्र संयोगः द्विविधः वर्तते अस्माकं मते। एकः जन्यसंयोगः, अपरश्च अजन्यसंयोगः। तत्र विभुद्वयसंयोगो नास्ति इति न, विभुद्वयसंयोगः जन्यसंयोगो न भवति, किन्तु अजन्यसंयोगस्तु
विभुद्रव्य विभुद्वयस्यापि वक्तुं शक्यते इति उक्तम्। कालस्य तु युगपदादिप्रत्ययस्य कालविषयत्वे कालस्य तु इति कॉमा स्थापनीया। युगपदादिप्रत्ययस्य कालविषयत्वे कालविषयत्व इन्द्रियजन्यत्वयोः वक्ष्यमाणत्वात् तस्य च सर्वेन्द्रियजन्यत्वात् सर्वैरपि इन्द्रियैः संयोगात् ग्रहणम्। कालस्य तु ग्रहणम् इत्यत्र अन्वयः। कालस्य तु ग्रहणं कथं? सर्वैरपि इन्द्रियैः संयोगात्। कालस्य सर्वेन्द्रियग्राह्यत्वम् इति सिद्धान्तः मीमांसकानां। सर्वैरपि इन्द्रियैः संयोगात् गृह्यते कालः। तत्र किं प्रमाणम् इति पृष्टे युगपदादिप्रत्ययस्य विषयत्व इन्द्रियजन्यत्वयोर्वक्ष्यमाणत्वात् युगपत् ज्ञातम् क्रमेण ज्ञातम् इत्यादि प्रत्ययः वर्तन्ते। युगपत् ज्ञातम्, इदानीं ज्ञातम् इत्यादि अनुभवः कालविषयत्वं विना न घटयितुं शक्यते। इदानीं दृश्यते, इदानीं श्रूयते इत्यत्र इदानीम् इति कालो भासते। तत्र कालः अनुमीयते इति वक्तुं न शक्यते। यदा घटो दृश्यते तदानीमेव घटकालोऽपि अनुभूयते। तर्हि तत्र घटग्राहकसामग्री एव कालञ्च गृह्णाति इति वक्तव्यम्। तस्मात् प्रत्यक्षज्ञाने नियमेन कालस्य विषयत्वं वक्तव्यम् इति कृत्वा प्रत्यक्षकरणमेव कालस्यापि ग्रहणं करोति इत्यङ्गीकर्तव्यम् इति कृत्वा युगपदादिप्रत्ययस्य कालविषयत्व इन्द्रियजन्यत्वयोर्वक्ष्यमाणत्वात् कालविषयत्वं कालविषयकत्वम् इत्यर्थः। कालविषयकत्वम् इन्द्रियजन्यत्वं च वक्ष्यते इति कृत्वा तस्य सर्वेन्द्रियजन्यत्वात् सर्वैरपि इन्द्रियैः संयोगात् कालस्य ग्रहणम्। यदा तु चक्षुरादिसंयुक्तेषु पूर्वोक्तेषु पृथिव्यादिषु तदात्मभूतानां जातिगुणकर्मणां ग्रहणं तदा संयुक्ततादात्म्यं सन्निकर्षः। पश्यतु, संयोगेन केषां ग्रहणं भवति इत्युक्तम्। इतः परं संयुक्ततादात्म्यमिति द्वितीयः सन्निकर्षः वर्तते खलु। तत् कथम् उपयुज्यते इत्युक्ते चक्षुरादिसंयुक्तेषु पूर्वोक्तेषु पृथिव्यादिषु तदात्मभूतानां जातिगुणकर्मणां द्रव्ये विद्यमाना या जातिः, द्रव्ये विद्यमानाः ये गुणाः, द्रव्ये विद्यमानानि यानि कर्माणि तानि सर्वाण्यपि तदात्मभूतानि भवन्ति, द्रव्यात्मकानि भवन्ति। द्रव्यस्य गुणस्य च तादात्म्यसम्बन्धः, द्रव्यस्य जातेश्च एवमेव गुणस्य द्रव्यस्य जातेश्च तादात्म्यसम्बन्धः, द्रव्यस्य क्रियायाश्च तादात्म्यसम्बन्धः इत्येवं तदात्मभूतानां जातिगुणकर्मणां ग्रहणं कर्तव्यं। तदर्थं संयुक्ततादात्म्यं सन्निकर्षः तदुक्तम्। रूपादीनां तु संयुक्तद्रव्यतादात्म्यमेव नः प्रतीतिकारणं तस्मात् न सम्बन्धान्तरस्पृहा इति। नैयायिकैरुक्तरीत्या अनेके सन्निकर्षाः अस्माभिः न इष्यन्ते, तत्र स्पृहा नास्ति। सम्बन्धान्तरे नैयायिकोक्तरीत्या अनेकसन्निकर्षस्वीकारे द्वयातिरिक्त षट्सन्निकर्षादिस्वीकारे स्पृहा नास्ति इति। यदा तु जातिगुणकर्मगतानां सत्ता रूपत्वकर्मत्वादीनां ग्रहणं तदा तेषामेव परम्परया तादात्म्यसम्भवात् संयुक्ततादात्म्यमेव सन्निकर्ष इति मन्यामहे। पश्यतु, तार्किकाः पृच्छन्ति, भोः अन्ततो गत्वा सन्निकर्षत्रयं वा अपेक्षते खलु? यतोहि संयोगः संयुक्ततादात्म्यं, संयुक्ततादात्म्येन द्रव्ये विद्यमानानां गुणादीनां ग्रहणं भवति। गुणे विद्यमानस्य गुणत्वस्य ग्रहणं कथं भवति? गुणे विद्यमानं गुणत्वं कथं गृह्यते इति प्रश्नो भवति। तदा उच्यते तदर्थम् अन्यः सम्बन्धो नापेक्षते। यतः तादात्म्यम् इत्युक्ते तत्रापि अस्ति। द्रव्ये गुणस्य तादात्म्यमस्ति इत्युक्ते द्रव्ये गुणत्वस्यापि तादात्म्यमस्ति। तद् अग्रे वक्तव्यमस्ति। यतः तादात्म्यसिद्धिकाले अस्माभिः ज्ञायते, येन न्यायेन द्रव्यगुणयोस्तादात्म्यं सिद्ध्यति तेनैव न्यायेन गुणत्वेनापि सा तादात्म्यं सिद्ध्यति इति कृत्वा तादात्म्यमित्येव पर्याप्तम् इति एका रीतिः उच्यते। अग्रे रीत्यन्तरमपि उक्तम्। यदि अत्र परितोषो नास्ति तर्हि यद्वा यथा परे रूपत्वादिग्रहणाय संयुक्तसमवेतसमवायः इति सन्निकर्षः परैः स्वीक्रियते, तथा अस्माकमपि संयुक्ततदात्मतादात्म्यं नाम तृतीयसन्निकर्षः अस्तु इति स्वीकृतं। तदपि किञ्चित् इतोपि अस्तु इति आदौ द्वयमेव पर्याप्तं, तदेव सर्वत्र भवति इत्युक्तम्। अथवा तत्र यदि परितोषो नास्ति तर्हि अस्तु सन्निकर्षत्रयं, संयोगः, संयुक्ततादात्म्यं, संयुक्ततदात्मतादात्म्यम् इति संयुक्तसमवेतसमवायः इतिवत्
संयुक्ततादात्म्यतादात्म्यम् इति न वक्तव्यं, संयुक्तसमवेतम् इति वद तदात्मम् इति शब्दः। समवेतम् इति स्थाने तदात्म शब्दः, तादात्म्येन विद्यमानं तदात्मम्, तस्मात् संयुक्ततदात्मतादात्म्यम् इति अस्तु। सन्निकर्षोऽस्तु का हानिः? जातिगुणकर्मणाञ्च स्वाश्रयैस्तादात्म्यमेव सम्बन्ध इति पश्चात् साधयिष्यते इति उक्तम्। तादात्म्यं कथं? समवायः खलु इति पृष्टे तथा न, तादात्म्यमेव सम्बन्धो वक्तव्यः इति पश्चात् साधयिष्यते। तस्मात् द्वेधा त्रेधा वा सन्निकर्षः। स्पष्टम्। तार्किकाः पुनः तादात्म्यस्थाने समवायम् अभिषिञ्चन्तः अन्यथा सन्निकर्षमाहुः। इदं सर्वं व्याख्यानं नापेक्षते, तर्कसङ्ग्रहं ये पठित्वा आगच्छन्ति तेषामेव अस्मिन् ग्रन्थे प्रवेशः इति कृत्वा पुनर्न व्याख्येयमस्ति। संयुक्तः, संयोगः, संयुक्तसमवायः, संयुक्तसमवेतसमवायः, समवायः, समवेतसमवायः, विशेषणविशेष्यभावश्च इति षोडशः सन्निकर्षः। तत्र चक्षुरादिभिः संयोगात् द्रव्याणां ग्रहणं, चक्षुरादिसंयुक्ते द्रव्ये समवायात् गुणादीनां ग्रहणं, संयुक्ते द्रव्ये समवेतेषु गुणादिषु समवायात् गुणत्वादीनां ग्रहणं, शब्दस्य च आकाशगुणत्वाद् आकाशात्मकेन श्रोत्रेण समवायात् ग्रहणं, शब्दत्वस्य तु श्रोत्रसमवेते शब्दे समवायात् ग्रहणं, अभावस्य तु भावधर्मभूतयोः संयोगसमवाययोरभावात् संयुक्तभूतलादि विशेषणविशेष्यभावसन्निकर्षेण ग्रहणम्। इत्युक्ते भावात्मक भावग्राहकेषु भावग्राहकाः अन्ये सन्निकर्षाः, ते सन्निकर्षाः अभावविषये वक्तुं न शक्यन्ते इति कृत्वा विशेषणविशेष्यभावः इति अन्यः सन्निकर्षः उच्यते, तेन ग्रहणम्। तथैव समवायस्य अपि अद्रव्यत्वेन संयोगाभावात् समवायान्तराश्रयणे अनवस्थाप्रसङ्गात् विशेषणविशेष्यभाव एव सन्निकर्षः इति तार्किकाः। विशेषणविशेष्यभावरूपसन्निकर्षः केवलम् अभावस्य ग्रहणाय इत्येव न, समवायस्य ग्रहणायापि विशेषणविशेष्यभाव एव सन्निकर्षः। यतोहि संयोगेन समवायस्य ग्रहणं भवति वा? न भवति। यतः द्रव्ययोरेव संयोगः। इन्द्रियं यद्यपि द्रव्यं परन्तु समवायस्तु न द्रव्यं, तस्मात् समवायस्य ग्रहणाय संयोगसन्निकर्षः वक्तुं न शक्यते। तत्र तार्किकाणां द्वेधा रीतिः इति अवगन्तव्यम्। केचन तार्किकाः समवायस्य प्रत्यक्षत्वमेव न स्वीकुर्वन्ति, बहवः तथैव। तर्कसङ्ग्रहरीत्या तथैव वक्तव्यं, समवायो न प्रत्यक्षः। समवायः यदि प्रत्यक्षो नास्ति तर्हि तत्र तद्ग्राहकः सन्निकर्षो नापेक्षते। ये तावत् समवायं जन्यं वदन्ति ते समवायस्य प्रत्यक्षत्वं स्वीकुर्वन्ति। समवायः नित्यः अप्रत्यक्षः इति एकं मतम्, अपरं मतं समवायः जन्यः प्रत्यक्षश्च इति। तत्र समवायस्य जन्यत्वं प्रत्यक्षत्वं च ये वदन्ति तैः कः सन्निकर्षः तत्र समवायग्राहकः इति पृष्टे अभावग्राहकविशेषणविशेष्यभाव एव समवायग्राहकोऽपि इति तार्किकाः एकदेशिनः वदन्ति। तदादाय इदमुक्तं, प्राचीनाः तथा वदन्ति। तस्मात् तत्र समवायस्य ग्रहणाय अन्यः समवायः इत्युक्ते अनवस्था भविष्यति इति कृत्वा संयोगोऽपि न भवति समवायोऽपि न भवति। तस्मात् अन्यः सन्निकर्षः विशेषणविशेष्यभावः। अभावग्रहणाय क्लुप्तः यः सन्निकर्षः स एव समवायग्राहकोऽपि इति स्वीक्रियते, तदेव उक्तम्। तथैव समवायस्यापि अद्रव्यत्वेन संयोगाभावात् समवायान्तराश्रयणे अनवस्थाप्रसङ्गात् विशेषणविशेष्यभाव एव सन्निकर्षः इति के वदन्ति? तार्किकाः वदन्ति। तत्राद्यं त्रिविधं तावन्नाममात्रेण भिद्यते, समवायादयस्त्वन्ये सन्निकर्षाः निराश्रयाः इति खण्डनं। तत्र आद्यं त्रिविधं वर्तते खलु, त्रयः सन्निकर्षाः, संयोगः, संयुक्तसमवायः, संयुक्तसमवेतसमवायः इति। तत्र तु तत् केवलं नाममात्रेण भिद्यते। यतः तत्स्थाने अस्माभिरपि संयोगः, संयुक्ततादात्म्यं, तदात्मतादात्म्यम् इति स्वीकृतमेव। तस्मात् तत्र विवादो मास्तु। यतः तत्स्थाने अस्माभिरपि सन्निकर्षाः स्वीकृताः। अवशिष्टस्तु द्वयं वर्तते खलु, अवशिष्टं त्रयं वर्तते, समवायः, समवेतसमवायः, विशेषणविशेष्यभावः इति। तत्त्रयं नाङ्गीक्रियते। समवायादयस्त्वन्ये, समवायादयो नाम समवायः, समवेतसमवायः, विशेषणविशेष्यभावश्चेति इति त्रयः भवन्ति खलु। ते सन्निकर्षाः निराश्रयाः। निराश्रयाः नाम अप्रामाणिकाः इत्यर्थः। तस्य ग्राहकं प्रमाणं नास्ति। कुतो नास्ति इत्युक्ते अस्मद्रीत्या नास्ति इत्येव अर्थः।
तेषां रीत्या तु भवति, अस्मद्रीत्या नास्ति। यतोहि शब्दस्य हि श्रोत्रगुणत्वाभावात्, शब्दः श्रोत्रेन्द्रियस्य गुणो, श्रोत्रेन्द्रियस्य आकाशस्य गुणो न, किन्तु द्रव्यमित्युच्यते खलु। तर्हि द्रव्ययोः संयोगो भवति इति कृत्वा संयोगेन एव ग्रहणं भवति इत्युक्तत्वात् शब्दस्य हि श्रोत्रगुणत्वाभावात् समवायाख्यः समवेतसमवायाख्यश्च सन्निकर्षो निरवकाशः। अभावस्य च प्रत्यक्षत्वाभावात् समवायस्य च शशशृङ्गायमाणत्वात् विशेषणविशेष्यभावसन्निकर्षोऽपि हेयः इति। अभावज्ञानं प्रत्यक्षम् इति न स्वीक्रियते, किन्तु अभावज्ञानम् अनुपलब्धिप्रमाणजन्यम् इति स्वीक्रियते, तस्मात् प्रत्यक्षं न भवति। वेदान्तिनस्तु कदाचित्, वेदान्तिनामपि मध्ये एकदेशिनः परिभाषाकारैस्तथैव उक्तम्, अभावज्ञानम् अनुपलब्धिजन्यमपि प्रत्यक्षमेव इत्युक्तम्। तत्रापि शिखामणिकारैः प्रत्यक्षत्वं निराकृतं, तत्र विवादो वर्तते। मीमांसकास्तु अभावज्ञानस्य प्रत्यक्षत्वं नैव स्वीकुर्वन्ति, अभावस्य च प्रत्यक्षत्वं नास्ति इति कृत्वा अभावग्राहकसन्निकर्षो न वक्तव्यः। समवायस्तु, समवायः इति पदार्थः एव नाङ्गीक्रियते, समवायस्य च शशशृङ्गायमाणत्वात्, शशशृङ्गतुल्यः सः नास्ति इत्यर्थः, शशशृङ्गायमाणत्वात् तद्ग्राहकः विशेषणविशेष्यभावसन्निकर्षोऽपि हेयः नापेक्षते। किञ्च चक्षुस्संयुक्तेन अर्थेन अभावसमवाययोः विशेषणविशेष्यभावसन्निकर्षो न सम्भवति इत्युक्ते युक्त्यन्तरमपि वदति, विशेषणविशेष्यभावसन्निकर्षो न भवति इत्यत्र। किं कुतो न भवति इत्युक्ते दण्डीपुरुष इत्यादौ सम्बन्धान्तरपूर्वकस्यैव विशेषणविशेष्यभावस्य दर्शनात्, तत्र विशेषणविशेष्यभावः इति यत्र उच्यते तत्र सम्बन्धान्तरम् अपेक्षते, सम्बन्धान्तरम् अपेक्षैव विशेषणविशेष्यभावः। घटवत् भूतलम् इत्यत्र घटः विशेषणं, कुतः? संयोगसम्बन्धवत्वात्। एवञ्च विशेषणविशेष्यभावः यत्र उच्यते तत्र पुनः सम्बन्धान्तरं वक्तव्यम् इति लोके दृश्यते। अपि च विशेषणविशेष्यभावः ज्ञानसमकालीनः, विशेषणविशेष्यभावस्तु ज्ञानसमकालीनः, सः सन्निकर्षः इत्युच्यते चेत् ज्ञानात् पूर्वं खलु सन्निकर्षेण भवितव्यम्। तस्मात् समानकालीनः विशेषणविशेष्यभावः ज्ञानस्य जनकः कथं भवति इत्यपि प्रश्नः वर्तते। नव्यतार्किकास्तु किं कुर्वन्ति, विशेषणविशेष्यभावः इत्येकः संज्ञा तावदेव, स्वरूपसम्बन्धस्यैव तत्र संज्ञान्तरं तावदेव इति तत्र यथाश्रुतार्थो नास्ति इति वदन्ति। सा अन्या रीतिः भवतु। एते कथं खण्डयन्ति इत्युक्ते, किञ्च चक्षुस्संयुक्तेन अर्थेन अभावसमवाययोः विशेषणविशेष्यभावसन्निकर्षोऽपि न भवति। दण्डीपुरुष इत्यादौ सम्बन्धान्तरपूर्वकस्यैव विशेषणविशेष्यभावस्य दर्शनात् अभावसमवाययोश्च अर्थेन सम्बन्धान्तराभावात् इति उक्तम्। प्राभाकरास्तु संयोगः संयुक्तसमवायः समवायः इति त्रेधा सन्निकर्षमाहुः। प्राभाकरमते त्रेधा सन्निकर्षः। तत् कथम् इत्युक्ते, तन्मते रूपत्वादीनाम् अभावात् संयुक्तसमवेतसमवायो नाश्रयणीयः इति। संयुक्तसमवेतसमवायः इति नापेक्ष्यते तेषां मते। किमर्थमित्युक्ते, प्राभाकरमते गुणे जातिर्नाङ्गीक्रियते, रूपे रूपत्वमिति कश्चन धर्मो नाङ्गीक्रियते तैः, गुणे जातिर्नाङ्गीक्रियते, किन्तु जातिः द्रव्ये एव इति प्राभाकरमतम्। तदेव उक्तं, तन्मते रूपत्वादीनाम् अभावात्, रूपे रूपत्वमिति कश्चन अन्यः धर्मो नास्ति, रूपत्वादीनाम् अभावात् संयुक्तसमवेतसमवायो नाश्रयणीयः। शब्दत्वस्य अभावात्, शब्दत्वमपि नाङ्गीक्रियते इति कृत्वा शब्दत्वस्य अभावात् समवेतसमवायोऽपि नाङ्गीक्रियते, अभावस्य च अभावात् अभावपदार्थोऽपि नाङ्गीक्रियते इति कृत्वा समवायस्य च प्रत्यक्षत्वाभावात्, समवायस्तु अङ्गीक्रियते परन्तु समवायस्य प्रत्यक्षत्वं नाङ्गीक्रियते इति कृत्वा तत्रापि सन्निकर्षो नास्ति इति। समवायस्य प्रत्यक्षत्वाभावात् विशेषणविशेष्यभावोऽपि नाश्रयणीयः इति प्राभाकराणां मतं। तदपि मतं रूपत्वादीनां साधनात् तार्किकैरेव निराकृतं। तत्र रूपे रूपत्वम् इति जातिः नाङ्गीक्रियते इति प्राभाकरैर्यदुक्तं तन्न इति तार्किका एव तान् खण्डयन्ति। तस्मात् रूपत्वम् इति अस्ति, तस्य ग्रहणाय कश्चन सन्निकर्षो वक्तव्य एव इति तु प्राभाकरैः सह विवादः। तस्मात् अस्मदुक्तप्रकारे एव सन्निकर्षः इति। एतावता सन्निकर्षाणां निरूपणं जातम्। इतः परं तच्च ज्ञानम् इन्द्रियजन्यम्, इन्द्रियसन्निकर्षजं ज्ञानं त्रिविधं, निर्विकल्पकं सविकल्पकं चेति इत्यादि रूपेण अग्रे निरूपणं भविष्यति। एतावता समयः समाप्तः इति अद्य उपसंह्रियते। प्रश्नाः सन्ति चेत् प्रष्टुं शक्यते। आचार्य, प्रश्नः वर्तते।
तत्र शब्दस्य किञ्चित् द्रव्य अभिव्यञ्जकत्वं नास्ति इति कृत्वा परिशेषात् आकाशीयत्वम् इति स्वीकृतं, परन्तु निर्वातप्रदेशे शब्दस्य न आकाशस्य किञ्चित् द्रव्य अभिव्यञ्जकत्वं अन्यत्र क्लुप्तं नास्ति, किञ्चित् अभिव्यञ्जकत्वं न क्लुप्तं। यथा पृथिव्यादीनां तत्र गन्धाभिव्यञ्जकत्वं, वायोः स्पर्शाभिव्यञ्जकत्वम्, एवञ्च तत्तद् अभिव्यञ्जकत्वेनैव अभिव्यञ्जकत्वं लोके क्लुप्तम् इति कृत्वा अन्यत्र आश्रयितुं शक्यते। आकाशस्य तथा किमपि वक्तुं न शक्यते इति कृत्वा परिशेषन्यायेनैव वक्तव्यम् इति उक्तम्। शब्दस्य अभिव्यञ्जकः वायुः इति वक्तुं न शक्यते वा? निर्वातप्रदेशे शब्दः न दृश्यते इति कृत्वा। निर्वातप्रदेशे न दृश्यते इति वा? तत् शब्द निर्वातप्रदेशे वायुर्न दृश्यते, सत्यं। तद्विषये चिन्ता अग्रे कर्तव्या, तार्किकैरेव कर्तव्या इति भाति। वायोः शब्दाभिव्यञ्जकत्वम् इति आधुनिकरीत्या अस्माभिः चिन्तयितुं शक्यते। निर्वातप्रदेशे शब्दो नोपलभ्यते, निर्वातप्रदेशे शब्दो नोपलभ्यते इति कृत्वा वायोरेव अभिव्यञ्जकत्वम् इति कुतो न कल्पनीयम् इति शङ्का भवत्येव। आधुनिकरीत्या तु शङ्का भवति, परन्तु अत्र ग्रन्थे निरूपितरीत्या तु तदपि खण्डयितुं शक्यते। ग्रन्थे निरूपितां रीतिं पश्यतु। अन्याभिव्यञ्जकत्वं नास्ति। इदानीं वायोः अन्याभिव्यञ्जकत्वम् अस्ति इति कृत्वा तदेव अन्याभिव्यञ्जकमिति न स्वीक्रियते इति उक्तं खलु। इयम् एका व्याप्तिः तत्र स्थापिता अस्ति प्रथमतः। अन्यारम्भकस्य इन्द्रियस्य अन्यारम्भकत्वं नास्ति, अन्याभिव्यञ्जकस्य अन्याभिव्यञ्जकत्वं नास्ति। इयमेव व्याप्तिः एका स्थिरीकृता अस्ति इति कृत्वा तदनुसारेण उक्तं स्यात् इति भाति। परन्तु इयं व्याप्तिस्तु प्रत्यक्षेण बाधयितुं शक्यते। प्रत्यक्षेण बाधयितुं शक्यते इयं व्याप्तिः। निर्वातप्रदेशे वायुग्रहणं गृहीतमेव प्रत्यक्षेण। सत्यं, निर्वातप्रदेशे गृहीतम् इति तु इदानीं निर्वातप्रदेशः इति काचन कल्पना प्राचीनकाले न भवति इति भाति। निर्वातप्रदेशः तत्र अन्वयव्यतिरेकादिपरिशीलनं न जातमित्येव मम भाति इत्येव भाति। अन्या काचन युक्तिः मया न ज्ञायते। तत्र तद् सः विषयः न चिन्तितः स्यात् इत्येव मम विचारः। अन्यथा यदि वायोः शब्दाभिव्यञ्जकत्वस्वीकारे अन्यत् किमपि बाधकं नास्ति, परन्तु अत्र उक्तम् एकं बाधकं वर्तते। यतोहि वायोः अन्याभिव्यञ्जकत्वं दृष्टम् इति कृत्वा अन्याभिव्यञ्जकस्य अन्याभिव्यञ्जकत्वं नास्ति इति एका व्याप्तिः प्रथमतः स्थिरीकृता। तर्हि पुनः आकाशस्य वा इति आकाशात्मकत्वं श्रोत्रेन्द्रियस्य। आकाश एव पश्यन्तु, इदम् एकं ज्ञातव्यम्। आकाशः वायोरभिव्यञ्जकः इति नोक्तं, न क्षम्यताम्, आकाशः शब्दाभिव्यञ्जकः इति नोक्तम्। आकाशः श्रोत्रेन्द्रियम् आकाशात्मकम् इत्युक्तं। श्रोत्रेन्द्रियस्य आकाशात्मकत्वं परिशेषन्यायेन इति उच्यते। स च परिशेषन्यायेनैव वक्तव्यः, यथा अभिव्यञ्जकत्वेन वक्तुं न शक्यते इति। भवता किमुच्यते, वायोरेव शब्दाभिव्यञ्जकत्वम् अस्तु, तथा च वायुवात्मकमेव श्रोत्रेन्द्रियमस्तु इति प्रष्टव्यं। वायुवात्मकत्वं भवद्रीत्या भवच्चिन्ता अनुसारेण श्रोत्रेन्द्रियस्य वायुवात्मकत्वं सिद्ध्येत्। तदानीम् एते किं बाधकं मन्यन्ते, अन्येन्द्रियारम्भकस्य अन्येन्द्रियात्मकत्वं नास्ति इति। वायोः त्वगिन्द्रियारम्भकत्वं दृष्टं, त्वगिन्द्रियारम्भकत्वं दृष्टमिति कृत्वा अन्येन्द्रियारम्भकत्वं जातम्। अन्यस्य कस्यापि इन्द्रियस्य अन्येन्द्रियारम्भकस्य अन्येन्द्रियारम्भकत्वं नास्ति, तस्यापि उत्तरं वक्तव्यम्। इयमपि एका व्याप्तिरस्ति, अन्येन्द्रियारम्भकस्य अन्येन्द्रियात्मकत्वं नास्ति इति। तस्मात् त्वगिन्द्रियारम्भकस्य वायोः श्रोत्रेन्द्रियात्मकत्वं न वक्तव्यम् इति एतैः आलोचितं स्यात्। ग्रन्थरीत्या तथैव वक्तव्यम्। अन्यत् उपरि प्रश्नः भवति, तत् सर्वैरपि चिन्तनीयमेव। प्रणम्यन्ते आचार्याः। आम् आचार्याः, अजन्यसंयोगः इत्युक्ते नित्यसंयोगो वा? सत्यं, नित्यसंयोगस्य तात्पर्यं किम्? अजन्यसंयोगो नाम नित्यसंयोगः इत्येव अर्थः। संयोगस्य नित्यत्वम् अङ्गीकुर्वन्ति वा? एवं मीमांसकाः अङ्गीकुर्वन्ति। एवं यतः तार्किकास्तु नाङ्गीकुर्वन्ति। किमर्थम् इत्युक्ते विभुद्वयसंयोगमेव न स्वीकुर्वन्ति, नित्यसंयोगं न स्वीकुर्वन्ति। इदानीं विभोः मूर्तद्रव्येण संयोगं स्वीकुर्वन्ति, परन्तु सोऽपि नित्यो नास्ति। किमर्थं? मूर्तद्रव्यस्य नाशो भविष्यति, तस्मादिति कृत्वा नित्यो नास्ति, नश्यति इत्येव।
नाशं स्वीकुर्वन्ति तार्किकाः, एते तु नित्यं संयोगं स्वीकुर्वन्ति। तावदेव। विभुद्वयसंयोगो नित्यः इति। आम्। आचार्य दृक् संयोगादित्यस्य कोऽर्थः आचार्य? दृक् संयोगादित्यस्य चक्षुसंयोगादित्यर्थः। दृक् इत्युक्ते चक्षुरिन्द्रियम्। तावदेव। एवम् एवं तथैव। आम् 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 आचार्य, प्रणमामि आचार्य। आम्, आचार्य नमस्कारः। आम्। तत्र विभुद्वयसंयोगः यः उक्तः सः अजन्यः नित्यः इत्युक्तं, तर्हि तादात्म्यं समवाय इत्येव स्वीकर्तुं शक्यते, पुनः समवाय इति किमुच्यते? किं नावगतं? विभुद्वयसंयोगः नित्यः, किं पृच्छ्यते? सर्वदा सम्बद्धं भवति इति कृत्वा समवायः अथवा तादात्म्यम् इत्येव स्वीकर्तुम् उचितम् इति। न न, तादात्म्यस्थले तादात्म्यसम्बन्धस्य सिद्धिरेव अन्यादृशी वर्तते। तत्र नित्यसम्बन्धः यत्र भवति तत्र तादात्म्यमिति न। तादात्म्यस्थले सामानाधिकरण्यप्रतीतिरपेक्षते। तदन्यथानुपत्या एव तादात्म्यसम्बन्धं साधयन्ति। नीलो घटः इति सामानाधिकरण्यप्रतीतिबलात् तादात्म्यसम्बन्धम् एते साधयन्ति। तत्र विभुद्वयस्य सामानाधिकरण्यप्रतीतिर्नास्ति। कालः आकाशः इति नास्ति। तस्मात् नित्यसंयोगो वक्तव्यश्च तादात्म्यसम्बन्धः एव भवतु इति न प्रष्टुं शक्यते। यथा तादात्म्यसम्बन्धस्तु नित्यस्थलीयसम्बन्धत्वेन रूपेण सह न सिद्धः। तत्र तादात्म्यसाधकं प्रमाणम् अन्यदेव, तेन प्रमाणेन अत्र वक्तुं न शक्यते इत्येव। यतः भिन्नत्वेन प्रतीतिरस्ति। कालः अन्यः, आकाशः अन्यः, तयोः सम्बन्धः नित्यः, तावदेव। तस्मात् संयोगे एव, समवायस्तु नाङ्गीक्रियते इति कृत्वा संयोगः, यतः क्लुप्तसंयोगः एकः नित्यः इति कल्प्यताम्, तदर्थम् अतिरिक्तसमवायः न कल्पनीयः इति मन्यन्ते। तस्मात् संयोग एव द्वेधा कल्प्यते, तावदेव लाघवात्। समवायं न स्वीकुर्वन्ति। तादात्म्यं च अत्र न भवति, तादात्म्यं न वक्तुं शक्यते, यतः भेदप्रतीतिरस्ति। आकाशः कालो न इति भेदप्रतीतिरस्ति। तस्मात् तत्र न वक्तुं शक्यते इति आशयः। तत्र चक्षुः त्वक् उभयं द्रव्यग्राहकम् इन्द्रियम् इत्युक्तं। वर्णात्मकशब्दस्य तु द्रव्यत्वात् तद्ग्राहकं श्रोत्रेन्द्रियमपि द्रव्यग्राहकम् इति वक्तुं न शक्यते वा? शक्यते शक्यते, मीमांसकरीत्या अवश्यं शक्यते, तार्किकरीत्या न शक्यते इति। तार्किकरीत्या द्रव्यग्राहकम् इन्द्रियत्रयं द्रव्यग्राहकमस्ति, वस्तुगत्या द्वयं न, इन्द्रियत्रयं द्रव्यग्राहकमस्ति। मनः अपि द्रव्यग्राहकमेव, आत्मनो ग्रहणं करोति इति कृत्वा तार्किकरीत्या तथा उक्तं, तावदेव। मीमांसकरीत्या द्रव्यग्राहकाणि इन्द्रियाणि चत्वारि वर्तन्ते: मनः, चक्षुः, त्वक्, श्रोत्रञ्च, तथैव वक्तव्यम्। नमस्ते आचार्य। दण्डीपुरुषः इत्यत्र पूर्वसम्बन्धः नाम कः? तदेव दण्डीपुरुषः इत्यत्र इति एका प्रतीतिः। तत्र दण्डः विशेषणं, पुरुषः विशेष्यः, एवं वर्तते खलु। तर्हि दण्डस्य पुरुषस्य च कः सम्बन्धः इति पृष्टे विशेषणविशेष्यभावः इति उच्यते। परन्तु विशेषणविशेष्यभावः यत्र अस्ति तत्र अवश्यम् अन्येन सम्बन्धेन भवितव्यम् इति नियमो वर्तते। यतोहि सम्बन्धत्वं नाम किम् इति पृष्टे तार्किकाः वदन्ति, सम्बन्धत्वं नाम विशिष्टबुद्धिनियामकत्वं सम्बन्धत्वम् इति। विशिष्टबुद्धिनियामकत्वेनैव सम्बन्धः इति पदार्थः अस्माभिः साधयितुं शक्यते। तथा च किं भवति, दण्डीपुरुषः इत्यत्र दण्डविशिष्टपुरुषविषयकं ज्ञानं विशिष्टबुद्धिः जायते। तत् कस्मात् कारणात् जायते इत्युक्ते दण्डस्य पुरुषस्य च संयोगो वर्तते, तस्मादेव। एवञ्च दण्डस्य पुरुषस्य च यदि संयोगो न स्यात् तर्हि दण्डीपुरुषः इति ज्ञानं भवति वा? न भवति। तस्मात् दण्डीपुरुषः इत्येवं विशेषणविशेष्य भाव अवगाही प्रत्ययः यद्यस्ति तर्हि अवश्यं तत्र सम्बन्धान्तरं च अस्ति। यतः विशिष्टबुद्धिनियामकत्वं, विशिष्टबुद्धिप्रयोजकत्वम् अथवा विशिष्टबुद्धिजनकत्वम् इति सम्बन्धस्य लक्षणं। तस्मात् विशिष्टबुद्धिजनकत्वेन रूपेण अन्यः सम्बन्धः तत्र अपेक्षते इति आयाति। एवञ्च भवता विशेषणविशेष्यभावः सम्बन्धः सन्निकर्षः इत्युच्यते चेत् विशेषणविशेष्यभावोऽपि किं कृतः इति प्रश्नो भवति। तर्हि तस्य कृते अन्यः सम्बन्धो वक्तव्यो भवति। तर्हि स एव सन्निकर्षः इत्यस्तु इति स्यात्। तदेव उच्यते विशिष्टबुद्धिस्थले विशेषणविशेष्यभाव एव सम्बन्धः इति न, विशेषणविशेष्यभावसिद्ध्यर्थम् अन्यः सम्बन्धः अपेक्षते इति दण्डीपुरुषः इत्यत्र संयोगः वर्तते। एवं रीत्या सर्वत्र द्रष्टव्यम्। आचार्य, मीमांसकैः
जातौ अपि सत्तारूपजातिः अङ्गीक्रियते तथा च रूपत्वे अपि सत्तारूपजातिः अस्ति तथा च रूपत्वे या सत्ताजातिः सा सत्ताजातिः संयुक्त तदात्म तादात्म्य सम्बन्धेन गृह्यते इति वक्तव्यम् आपतति। रूपत्वे सत्ताजातिः स्वीक्रियते इत्युक्तं वा नो जातौ सत्ताजातिः स्वीक्रियते खलु हा सत्यम् आचार्य। जातौ सत्ताजातिः स्वीक्रियते इत्युक्तं वा आमाम् आचार्य। एवम् एवं जातौ सत्ताजातिः स्वीक्रियते चेत् अयं क्लेशः वर्तते एव इतोपि एकं तादात्म्यं वक्तव्यम् इति इत्युक्ते अत एव प्रथमपक्षः श्रेयान् इति मम भाति यतः एकं तादात्म्यं स्वीकृत्य तत्र स्थापनीयम् एकं तादात्म्यं नाम संयोगः संयुक्ततादात्म्यम् इति द्वयं स्वीकर्तव्यम् अनन्तरं सर्वत्र तादात्म्यमेव इति उच्यते चेत् क्लेशो न भवति इतोपि अग्रे गुणत्वग्रहणाय इतोपि एकं तादात्म्यं संयुक्ततदात्म्यतादात्म्यम् इत्युक्ते भवदुक्तक्लेशः भवेदेव तदा अग्रे स्वीकर्तव्यमेव स्यात् प्रश्नः समीचीनः अतः प्रथमपक्षः स्वीकर्तव्यः अन्यथा भवदुक्तरीत्या स्वीकर्तव्यमेव संयुक्त किं तदात्म तदात्म्यम् इति स्वीकर्तव्यं स्यात् अस्मिन् विषये अन्यत्र कुत्रचित् अस्ति वा इति न दृष्टं न ज्ञायते चिन्तनीयमेव मयापि न चिन्तितं तदात्मतादात्म्यमिति न दृष्टं परन्तु इदानीं जातौ सत्ताजातिः स्वीक्रियते चेत् अयं क्लेशः तदा सा अस्ति अयं प्रश्नस्तु अस्ति एव समापयामः इति भाति आचार्य। यदि प्रश्नाः सन्ति तर्हि ग्रूप् मध्ये प्रष्टुं शक्यते। एवम् आचार्यमतपाथोधौ बालानपि निनीशतां भीमतां कोऽपि गोपालः पोतैवास्तु नः। श्रीगुरुभ्यो नमः। ओं तत्सत्।